अर्हन्तो भगवन्तैन्द्र महिताः सिद्धाश्च सिद्धीश्वराः आचार्या जिन शासनोन्नतिकराः पूज्या उपाध्यायकाः श्री सिद्धान्त सुपाठिका मुनिवरा रत्नत्रयाराधिका पञ्चैते परमेष्ठिनः प्रतिदिनं कुर्वन्तु ते मङ्गलम् कुर्वन्तु मे मङ्गलम् श्रीमन्नम्रसुरासुरी प्रद्योतरत्न प्रभा भास्वत पादनखेन्दवः प्रवचना बोधिन्दवः स्थायिनः ये सर्वे जिनसिद्ध सूर्यनुगतास्ते पाठकाः साधवः स्तुत्या योगी जनैश्च पञ्च गुरवः कुर्वन्तु ते मङ्गलम् कुर्वन्तु मे मङ्गलम् सम्यक् दर्शन बोध वृत्त ममलम् रत्नत्रयम् मुक्ति श्रीनगराधिनाथ जिनपद युक्तोपवर्ग प्रद धर्म सूक्ति सुधा चैत्यमखिल चैत्यालय श्यालय प्रोक्तं च त्रिविधं चतुर् कुर्वन्तु ते मङ्गलम् कुर्वन्तु मे मङ्गलम् नाभियादिजिनाः प्रशस्तवदनाः ख्याताश्चतुर्विंशतिः श्रीमन्तो भरतेश्वरप्रभृतयो ये चक्रिणो द्वादश ये विष्णु प्रतिविष्णुलाङ्गलधरा सप्तोत्तराविंशतिः त्रयकाले प्रथितास्त्रिषष्टिपुरुषाः कुर्वन्तु ते मङ्गलम् कुर्वन्तु मे मङ्गलम् ये सर्वोषधिरेद्धयः श्रुततपो वृद्धिङ्गतापञ्चये ये चाष्टाङ्गमहानिमित्तकुशलाश्चाष्टौ वियच्चारिणः पञ्चज्ञानधरास्त्रयोऽपि बलिनो ये बुद्धिरीथीश्वरा सप्तैते सकलार्चिता गणभितः कुर्वन्तु ते मङ्गलम् कुर्वन्तु मे मङ्गलम् ज्योतिरव्यन्तर्भावनामरग्रहे मीरोकुलाद्रोस्थितः जम्बूशाल्मलिचैत्यशाखिषु तथा वक्षायररूप्यात्रिषु
इक्ष्वाकार गिरोच कुंडल नगे द्वीपे च नंदीश्वरे शैले मनोजोत्तरे जिन ग्रहा कुर्वन्तु ते मंगलम कुर्वन्तु मे मंगलम कैलासे वृषभस्य निरवृति मही वीरस्य पावापुरे चंपायां वसुपूज्य सच्चिन पते सम्मेद शैले हतां शेषाणामपि चोर्जयन्त शिखरे नेमीश्वरस्यार्हतो निर्वाणावनयः प्रसिद्ध विभवः कुर्वन्तु ते मङ्गलम् कुर्वन्तु मे मङ्गलम् सर्पोहारलता भवत्यसि लता सत्पुष्पदा मायते सम्पत्येतरसायणं विषमपि प्रीतिं विधत्ते रिपुः देवायान्ति वशं प्रसन्न मनसः किं वा बहु ब्रूमहे धर्मादेव न भोऽपि वर्षति न गये कुर्वन्तु ते मङ्गलम् कुर्वन्तु मे मङ्गलम् योगर्भावतरोत्सवो भगवता जन्माभिषेकोत्सवो यो जातः परिनिष्क्रमेण विभवो यः केवलज्ञानभा यः कैवल्यपुरप्रवेशमहिमा सम्पादितः स्वर्गिभिः कल्याणानि च तानि पञ्च सततम् कुर्वन्तु ते मङ्गलम् कुर्वन्तु मे मङ्गलम् इत्थं श्रीजिनमङ्गलाष्टकमिदम् सौभाग्यसम्पत्करम् कल्याणेषु महोत्सवेषु सुधियस्तीर्थङ्कराणामुषः ये शृण्वन्ति पठन्ति तैश्च सुजनैर्धर्मार्थकामान्विता लक्ष्मीराश्रयते व्यपायरहिता निर्वाणलक्ष्मीरपि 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 विद्यासागरविश्ववन्द्यश्रमणम् भक्त्या सदा संस्तुवे सर्वोच्चं यमिनं विनम्य परमम् सर्वार्थसिद्धिप्रदम् ज्ञानध्यानतपोभिरक्तमुनिपम् विश्वस्य विश्वाश्रयम् साकारं श्रवणं विशालहृदयम् सत्यं शिवं सुन्दरम् सत्यं शिवं सुन्दरम् सत्यं शिवं सुन्दरम् विद्या गुरुः